वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्न कुरु मे देव सर्वकार्येषु सर्वदा। नमो नमः। मम नाम मनीषा धळ। मम अनुक्रमांक 89 वर्तते। अहं केन्द्रीय संस्कृत विश्वविद्यालय से रणवीर परिसरे शिक्षाशास्त्रे प्रथम वर्षस्य छात्रा अस्मि। मम मार्गदर्शकः अखिलेश महोदयः। अहम् इदानीं वैदिकशिक्षाविषये किञ्चित् वदामि। वैदिकशिक्षाप्रणाली विश्वस्य आद्या शिक्षाप्रणाली इति कथ्यते। इयं शिक्षाप्रणाली कदा प्रादुर्भूता इत्यस्मिन् विषये विद्वांसु ऐक्यमतं नास्ति, परन्तु वैदिकशिक्षाप्रणाली न केवलं भारतस्य अपितु विश्वस्यैव प्राचीनशिक्षाप्रणाली इति सर्वैः शिक्षाशास्त्रिभिः मुक्तकण्ठेन उद्घोष्यते। तत्रापि सम्पूर्णभारतस्य इतिहासः, आचार-विचार, जीवनपद्धतिः, संस्कृति, धर्म, जनजातिविशेषताश्च वलिष्यन्ति। वेदस्यापि निर्दिष्टः कर्ता नास्ति। ब्राह्मणः अहोसीत् सृष्टिकर्तुं मुखरविन्दात् निःसृत वेदराशि ऋषयः महता प्रयासेन अप्राप्तवान्। अतः एव उच्यते मन्त्रदुष्टारः ऋषयः इति एव ब्राह्मणः उत प्रजापते मुखरविन्दात् निर्गतः अखण्डः वेदव्यासः लोकस्य सुखबोधाय पृथक् कृतवान्। अतः एव तस्य वेदव्यासः इति नाम। वेदं व्यास्यति पृथक् करोति इति वेदव्यासः। अखण्डः वेदः वेदव्यासेन ऋक्-यजुः साम अथर्वेति चतुर्धा विभक्तिः। एतेषु चतुर्दशु वेदेषु शिक्षाया शिक्षकस्य पाठ्यक्रमस्य गुरुशिष्यसम्बन्ध अनुशासनस्य शिक्षणविधीनां च विषये नैकानि प्रमाणानि उपलभ्यन्ते। सा विद्या या विमुक्तिः इत्यादि उपनिषद्वाक्यं वैदिकशिक्षायाः अन्तिमलक्ष्यं किम् इति करोति। विद्या शिक्षा इत्यन्तरे विमुक्तेः अथवा मोक्षस्य स्वरूपं वैशिष्ट्यं च वैदिकवाङ्मये सुपादितं वर्तते। वैदिकशिक्षाप्रणाल्याः छात्राः गुरुकुले स्थित्वा गुरुः सर्वविधसेवां कुर्वन् विद्या अधिगच्छति स्म। अतः एव अस्या प्रणाल्या गुरुकुलशिक्षाप्रणाली इत्यपि नामान्तरं वर्तते। सर्वप्राचीनशिक्षाया वर्तते वैदिककालीनशिक्षा। अस्या शिक्षायाः उद्देश्यानि भवन्ति ईश्वरभक्तिः, धार्मिकभावनायाः विकासः, चरित्रनिर्माणः, व्यक्तित्वस्य विकासः, सामाजिक उत्तरदायित्वस्य निर्वहणं, सामाजिककुशलतायाः वृद्धिः, राष्ट्रियसंस्कृतेः संरक्षणम् इति। शिक्षणसंस्था पूर्वकुले शिक्षार्जनं कर्तुं गुरुकुलः, आश्रमः, पाठशाला, चरण, घटिका, परिषद्, सम्मेलनं, चषकः, विद्यापीठं, राजसभा इत्यादीनि आसन्। एतेषु संस्थासु विद्या अध्ययनादिकं ब्रह्मानन्दे प्रचलितं स्म। गुरुकुलपद्धतिः वैदिककाले शिक्षायाः प्रमुखविशेषत्वः गुरुकुलपद्धतिः आसीत्। गुरुकुलनगरस्य नद्याः वा समीपे आसन्। तत्राप्य ब्रह्मचारिणः समीपस्थात् ग्रामात् भिक्षावृत्तिं कृत्वा विद्या अध्ययनं कुर्वन्ति स्म। इदानीं विद्यारम्भसंस्कारः, उपनयनसंस्कारः, समावर्तनसंस्कारः इत्यादयः संस्काराः गुरुकुलाद्यः प्रचलितस्मिन्। वैदिककालीनशिक्षायाः प्रारम्भः उपनयनसंस्कारात् अनन्तरं भवति। अयम् उपनयनसंस्कारः ब्राह्मणानां गर्भाष्टमवर्षे भवेत्। पाठ्यक्रमः पुराकाले छात्राणाम् अध्ययनार्थं 4 वेद, साङ्ग, पाङ्ग, पुराणादिकम् आसीत्।